OM OM, Om. Om namo. भगवते ओम नमो भगवते ओम नमो भगवते वसुदेवाय गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्मा तस्मै श्रीगुरवे नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः Om Shri Bri Saraswati Namaha. Hari Tat Tatsat Shri Guru Namaha. Hari Om, everyone, and welcome to another session of Gita Yoga. Today we'll be learning at 19, 20, and 21 from the second chapter. एज यूजल प्लीज रिपीट हंतारम, हंतारम, वॉयी बी चा मन्यते मन्यते हतम हतम उभाव, उभाव, ताव, ताव, न न विजानीतः विजानीतः न न आयम आयम हंति हंति न न हन्यते हन्यते य एनं वेत्ति हन्तारम् य एनं वेत्ति हन्तारम् यश्चैनं मन्यते हतम् यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो उभौ तौ न विजानीतो नायं हन्ति न ना हन्यते नायं हन्ति न ना हन्यते य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् य एनं वेत्ति हन्तारम् यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न ना हन्यते य एनं वेत्ति हन्तारम् यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो ಆಫ್ ದ ಸೋಲ್ ಕ್ಯಾನ್ ಅಂಡ್ ದ ಸೋಲ್ ಕ್ಯಾನ್ ಬಿ ಸ್ಲೇನ್ ಫಾರ್ ಟ್ರೂಲಿ ದ ಸೋಲ್ ನೈದರ್ ಕಿಲ್ಸ್ ನಾರ್ ಕ್ಯಾನ್ ಇಟ್ ಬಿ ಕಿಲ್ಡ್ ಯಾರು ಆತ್ಮ ಕೊಲ್ಲುತ್ತದೆ ಮತ್ತು ಆತ್ಮವನ್ನು ಕೊಲ್ಲಬಹುದು ಎಂದು ಭಾವಿಸುತ್ತಾರೆ ಅವರಿಬ್ಬರೂ ಅಜ್ಞಾನದಲ್ಲಿ ಇದ್ದಾರೆ ನಿಜವಾಗಿ ಆತ್ಮವು ಕೊಲ್ಲುವುದಿಲ್ಲ ಅಥವಾ ಆತ್ಮವನ್ನು ಕೊಲ್ಲಲಾಗುವುದಿಲ್ಲ न न जायते जायते म्रियते म्रियते वा वा कदाचित कदाचित न न अयं अयं भूत्वा भूत्वा भविता भविता वा वा न न भूयः भूयः

भूय भूय नित्यः नित्यः शाश्वतः शाश्वतः शाश्वत अयम पुराणः पुराण न, न न हन्यते हन्यते हन्यमाने हन्यमाने शरीरे शरीरे न जायते म्रियते वा कदाचिन न जायते म्रियते वा कदाचिन नायं भूत्वा भविता वा न भूयः भूत्वा भविता वानभूयः अजो नित्यः शाश्वतोऽयं पुराणो अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे न हन्यते हन्यमाने शरीरे

त्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे न जायते म्रियते वा कदाचिन् नायम् भूत्वा भविता वा न भूयः अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे न जायते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूयः

ಇಟ್ ಈಸ್ ನಾಟ್ ಡಿಸ್ಟ್ರಾಯ್ಡ್ ವೆನ್ ಬಾಡಿ ಇಸ್ ಡಿಸ್ಟ್ರಾಯ್ಡ್ ಆತ್ಮನು ಯಾವಾಗಲೂ ಹುಟ್ಟುವುದೂ ಇಲ್ಲ ಸಾಯುವುದೂ ಇಲ್ಲ ಆತ್ಮನು ಅಸ್ತಿತ್ವದಲ್ಲಿ ಇದ್ದರೂ ಯಾವುದೇ ಬದಲಾವಣೆ ಆಗುವುದಿಲ್ಲ ಆತ್ಮನು ಜನ್ಮರಹಿತನು ನಿತ್ಯನು ಶಾಶ್ವತನು ಮತ್ತು ಪುರಾಣನು ಶರೀರವು ನಾಶವಾದರೂ ಆತ್ಮನು ನಾಶವಾಗುವುದಿಲ್ಲ वेद वेद अविनाशनं अविनाशनं नित्यं नित्यं यह यह एनम् एनम् अजम् अजम् अव्ययम् अव्ययम् कथं तथं सः सः पुरुषः पुरुषः पार्थः पार्थ कम कम घातयति घातयति हन्ति हन्ति कम कम वेदा विनाशिनम् नित्यम् वेदा विनाशिनम् नित्यम् ये नम जम व्यय कथं सपुरुषः पार्थ कथं सपुरुषः पार्थ कं घातयति हन्तिकम् कं घातयति हन्तिकम् वेदाविनाशिनं नित्यं य एनमजमव्ययम् वेदाविनाशिनं नित्यम् यये नमजमव्ययम् कथं सपुरुषः पार्थ कं घातयति हन्तिकम् कथं सपुरुषः पार्थ कं घातयति हन्तिकम् वेदाविनाशिनम् नित्यम् यमजमव्ययम् कथं स पुरुषः पार्थ कंघातयति हन्तिकम् वेदाविनाशिनं नित्यम् य एनमजमव्ययम् कथं स पुरुषः पार्थ कं घातयति हन्तिकम् ಓ ಪಾರ್ಥ ಹೌ ಕ್ಯಾನ್ ಒನ್ ಹೂ ನೋಸ್ ದ ಸೋಲ್ ಟು ಬಿ ಇಂಪೆರಿಶೆಬಲ್ ಎಲ್ ಅನ್ಬೋರ್ನ್ ಇಮ್ಯೂಟಬಲ್ ಕಿಲ್ ಎನಿವನ್ ಆರ್ ಕಾಸ್ ಎನಿವನ್ ಟು ಕಿಲ್ ಓ ಪಾರ್ಥನೇ ಆತ್ಮವು ಅವಿನಾಶಿ ಶಾಶ್ವತ ಜನ್ಮರಹಿತ ಮತ್ತು ಬದಲಾಗದ್ದು ಎಂದು ತಿಳಿದಿರುವವನು ಯಾರನ್ನಾದರೂ ಹೇಗೆ ಕೊಲ್ಲಬಹುದು ಅಥವಾ ಯಾರನ್ನಾದರೂ ಕೊಲ್ಲಲು ಹೇಗೆ ಕಾರಣವಾಗಬಹುದು ಓ ಅಸೋಮ ಸದ್ಗಮಯ तमसोमा ज्योतिर्गमय मृत्योर्मा अमृतं गमय ॐ शान्ति शान्तिः शान्ति मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु हरिः ओं तत्सत् सर्वं श्रीकृष्णार्पणमस्तु Hari everyone. Thank you for joining today. Hari Thank you all. Thank you very much. Hari Om.